नमस्कार मित्रों, मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आपका हार्दिक स्वागत एवं अभिनंदन करता हूं। मित्रों, मेरे चैनल पे यदि आप पहली बार आए हों तो मेरे चैनल को आप सब्सक्राइब लाइक कर लें, जिससे कि गुरुजनों का विशिष्ट व्याख्यान, शास्त्रों का पंक्तिशः अध्ययन का वीडियो जैसे ही हम अपलोड करें वो तत्क्षण आपको नोटिफिकेशन के रूप में प्राप्त हो जाए। अपने इष्ट मित्रों को भी वीडियो शेयर करें जो संस्कृत अनुरागी हैं, जो विश्वविद्यालय महाविद्यालय के जो छात्र हैं, उन सबको, जो प्रतियोगी छात्र हैं, सबको इस अधिक से अधिक लोगों के पास लाभ मिले। मित्रों, आज के जो विशिष्ट वक्ता हैं, उस विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल की तरफ से, अपने पूरी टीम की तरफ से उनका हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए मित्रों, हम चलते हैं एक विशेष व्याख्यान की तरफ। धन्यवाद मित्रों। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरः स्वधा अन्याश्च हस्तचरण श्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। प्रेयांसः श्रेयांसश्च प्रतिभागिनः महतः सौभाग्यस्य यत् डॉक्टर राजकुमार महाशयेन अयं संरम्भः प्रारब्धः। एतेन महाभागेन प्रार्थितोऽहम् अद्य साहित्यशास्त्रम् अधिकृत्य वृत्तिविषये, तत्रापि अभिधावृत्तिविषये संक्षेपेण किंचित् विवक्षुर्भवामि। यद्यप्ययं महान् विषयः, यावन्तः शास्त्रकाराः सन्ति तेषु ये पदवाक्य प्रमाणज्ञान वैयाकरण मीमांसा नैयायिकादयः त एव पूर्वम् अधिकाधिकं विचारितवन्तः सन्ति। अतः एतेषां सर्वेषां विषयाणां सांगोपांगं विवेचनम् एकत्र एकस्मिन् व्याख्याने संभवं नास्ति। अथापि यथामति यथाकालम् अहं किंचित् भवताम् उपकाराय, लोकानाम् उपकाराय, संस्कृतमातुः संस्कृतभारत्याः कल्याणाय यथा ज्ञानं भवतां पुरस्तात् उपस्थापयामि। इदं तु भवन्तः जानन्त्येव यत्र साहित्यशास्त्रम् अन्तिमं शास्त्रं वर्तते। अत्र समेषां व्याकरणन्यायमीमांसादीनां शास्त्राणां यो हि सिद्धान्तः स सिद्धान्तः क्वचित् प्रत्यक्षतः क्वचित् परोक्षतश्च विवृतं वर्तते। अतएव काव्यप्रकाशस्य सुप्रसिद्धः टीकाकारः भट्टगोपालः, जेन काव्यप्रकाशे साहित्यचूडामणि नाम्नी टीका लिखिता वर्तते,
तेन उक्तं सर्वशास्त्रसारो हि साहित्यम्। एतद् यदाहं ब्रवीमि तदानीम् अन्ये शास्त्रीयाः पण्डिताः उद्विग्नाः भवन्ति। कश्चित् अहं पृष्टः अपि सर्वेषां शास्त्राणां सारभूतं साहित्यशास्त्रमिति वा? आम्, साहित्यशास्त्रे तत्सर्वं वर्तते यत् पूर्वतनेषु अर्थात् अस्माकं मीमांसा व्याकरणादिषु शास्त्रेषु ये सिद्धान्ताः सन्ति ते सर्वे अत्र विवेचिताः सन्ति खण्डन मण्डन पुरस्सरम्। अतः काव्यप्रकाशकारस्य श्रीमतः भट्टगोपालस्य सर्वशास्त्रसारो हि साहित्यम् इत्युक्त्या अहं स्वीकरोमि साहित्यशास्त्रं खलु समेषां व्याकरणन्यायमीमांसादिशास्त्राणां निस्यन्दभूतं वर्तते। एतत् अहम् अवैमि, यतोहि किञ्चित् अहं व्याकरणमपि जानामि, किञ्चित् दर्शनस्यापि पुस्तकानि पठितवान् अस्मि, साहित्यशास्त्रम् अपि पठामि। किन्तु यादृशं गाम्भीर्यम् अन्येषु शास्त्रेषु प्रतिपादितानां सिद्धान्तानां सुपरिनिष्ठितं विवेचनं साहित्यशास्त्रे वर्तते, तत् अत्यन्तं मनोहारी उपयोगी च वर्तते। अतो हेतोः तैः पदवाक्यप्रमाणज्ञैः यद्यत् सिद्धान्तितं तत्सर्वम् अस्मिन् साहित्यशास्त्रे खण्डनमण्डनपुरस्सरं साहित्याचार्यैः परिष्कृतम् इति मम मनसि प्रतिभाति। शब्दशक्तिविषयेपि सा एव रामकथा वर्तते। यथा लोके घटं निर्मातुं मृत्पिंडादि समवायी कारणेन दंडचक्रचीवरादि सहकारी कारणेन सह व्यापारवान् कुंभकारः घटं करोति, तथैव संस्कृतवाङ्मयेपि शाब्दबोधरूपं फलम् अवाप्तुं विद्वान् पदज्ञानकरणेन असाधारणं कारणं करणम् इति भवद्भिः अवधेयम्। पदज्ञानकरणेन शब्दशक्तिसहकारिणा च पदार्थज्ञानरूपं व्यापारम् आचरति विद्वान् इति। मुख्यं वर्तते शाब्दबोधज्ञानम्। तथा चोक्तं न्यायसिद्धान्तमुक्तावल्यां पदज्ञानं तु करणं द्वारं तत्र पदार्थधीः शाब्दबोधः फलं तत्र शक्तिधीः सहकारिणी। एतदेव अवधेयम्। अयमेव अस्माकं विचारविषयः, शक्तिधीः सहकारिणी। अर्थात् शाब्दबोधरूपे ज्ञाने अन्यानि कारणानि तु सन्त्येव शक्तिधीः धीर्ज्ञानम्। अत्र शक्तिपदं सामान्यार्थकं। शक्तिपदेन अभिधालक्षणाव्यञ्जनानां समेषां बोधः कर्तव्यः। किं जातं, पूर्वम् अभिधाम् एव जनाः, अभिधाम् एव विद्वांसः शक्तिपदेन अभिधीयन्ते स्म। परं यदा व्यापारस्य कृते शब्दार्थयोः सम्बन्धस्य कृते वृत्तिशब्दस्य प्रयोगः जातः, तदनन्तरं शक्तिपदम् अभिधा इति नाम्ना अभिहितं जातं। साहित्यशास्त्रे तु अभिधा नाम्ना एव शक्ति
सुप्रसिद्धा वर्तते। तो शक्तिधीः सहकारिणी पदज्ञानं तु करणं द्वारं तत्र पदार्थधीः शाब्दबोधः फलं तत्र शक्तिधीः सहकारिणी। एतस्याः कारिकायाः व्याख्यानम् इदानीम् अपेक्षितं न वर्तते, यतोहि व्यपायः स्यात्। भवन्तः विद्वांसः सन्ति, यावन्तः श्रोतारः सन्ति विद्वांसः सन्ति, अतः एतस्याः कारिकायाः अर्थं जानन्त्येव इति अहम् अवैमि। किन्तु शक्तिधीः सहकारिणी, सहकारी कारणरूपेण अस्माकं वृत्ति शाब्दबोधे कारणं भवति। शाब्दबोधो नाम वाक्यार्थबोधः। शाब्दबोध इति कथनेन शब्दात् जायमानस्य ज्ञानस्य बोधः इति न अवगन्तव्यं। शब्दपदम् अत्र उपलक्षणं वाक्यस्यापि। अतएव रसगंगाधरे रमणीयार्थप्रतिपादकः शब्दः काव्यम् इति पंडितराजेन जगन्नाथेन अभाणि। तत्र शब्दः इति वाक्यं काव्यं, रमणीयार्थप्रतिपादकः शब्दः काव्यम् अर्थात वाक्यं काव्यं। तो शाब्दबोधः वाक्यार्थबोधः। शक्तिः कः पदार्थः? तो शक्तिश्च पदेन सह पदार्थस्य सम्बन्धः। इयं शक्तिः एव साहित्यशास्त्रे वृत्तिपदेन अभिधीयते। वर्णार्थकाद् व्रीय धातोः तीन स्त्रियां तीन इत्यनेन तीन प्रत्ययं मन्ये करणाधिकरणयोश्च इति सूत्राधिकारे स्त्रियां तीन इति सूत्रेण तीन प्रत्यये वृत्तिशब्दः निष्पन्नो भवति। अयं वृत्तिशब्दः शास्त्रेषु साहित्यशास्त्रे अनेकेषु अर्थेषु प्रयुक्तो वर्तते। यथा भरताचार्यः वृत्तिं नाट्यवृत्तिषु प्रयुङ्क्ते। भारती सात्वती कैशिकी आरभटी रूपाः चतस्रः वृत्तयः सुप्रसिद्धाः इति समेपि साहित्यिकाः अवगच्छन्त्येव। तथात्युक्तं नाट्यशास्त्रे भारती सात्वती चैव कैशिक्यारभटी तथा चतस्रो वृत्तयो हेताः यासु नाट्यं प्रतिष्ठितम्। उद्धरणं क्वचित् सम्यक् उपस्थितं न स्यात्, तदर्थम् अहं क्षन्तव्यः, यतोहि उद्धरणानि सर्वदैव स्मृतिपथं न आयान्ति। तो नाट्यशास्त्रे वृत्ति कैशिक्यादिषु कृते वर्तते। एवमेव वृत्तिशब्दस्य प्रयोगः उद्भटाचार्येण कृतः। स च प्रयोगः वर्तन्ते अनुप्रासप्रकाराः आसु अधिकरणेऽर्थे प्रयुक्तो वर्तते। वृत्तिशब्दः वर्तन्ते अनुप्रासप्रकाराः आसु इति वृत्तयः। ताः वृत्तयः काः? तो उपनागरिका, परुषा, कोमला। काव्य प्रकाशम जे पठन्तः सन्ति ते नवम उल्लासे अनुप्रास अलंकार वर्णन प्रसंगे इमाः तिस्रः वृत्तयः पठन्ति। तो उपनागरिका, परुषा, कोमला, कोमला एव ग्राम्या इति पदेन अभिधीयते। एवमेव वृत्तयः अभिधा लक्षणा व्यंजना अपि सन्ति। इमाः अभिधादयः वृत्तयः शब्दवृत्तयः सन्ति, शब्दशक्तयः सन्ति। शाब्दबोधे इमाः एव वृत्तयः सहकारी कारणरूपा सन्ति। कुतः? पदार्थज्ञाने साधनभूतत्वात्। विचारयन्तु। यथा सरोजम इति पदं वर्तते। तो सरोजम पदं
सरसि जायते इति सरोजम जनिर्डः इति सूत्रेण डः प्रत्ययोऽत्र वर्तते। सरोजम इति पदम मत्स्य मशक कीटादीन अर्थान विनिवार्य केवलं कमल रूपम अर्थम एव बोधयति। कुतः बोधयति? यतो हि सरोज पदस्य अथवा सरोज पदम कमल रूपेर्थे संकेतितं वर्तते। तेनैव संकेत सामर्थ्येन कमल रूपम अर्थम बोधयति सरोजम इति पदम। तथैव पदार्थ ज्ञाने कारणभूतत्वात् सहकारी कारण रूपाः इमाः शक्तयः शब्दबोधे साहाय्यम् आचरन्ति। किंच लोकव्यवहारे प्रवृत्तिनिवृत्त्योः आधारः शब्दः। भवन्तः जानन्त्येव इह जगति तले यावन्ति वस्तूनि सन्ति तेषां समेषां वस्तूनां नाम संज्ञा वर्तते। तेषां वस्तूनाम् अवापोद्वापाय वयं शब्दं प्रयुञ्ज्मः। शब्दं श्रुत्वा जनः तत्र प्रवृत्तो भवति। लोके प्रवृत्तिः द्विविधा एव जायते। लोके जनानां मनसि द्विधा एव व्यवहारो भवति। क्वचित् कस्मिंश्चित् वस्तुनि प्रवृत्तिः क्वचित् कस्माश्चित् वस्तुनः निवृत्तिः। अनयोः द्वयोः एव प्रवृत्तिनिवृत्त्योः कारणम् अस्माकं शब्दः एव वर्तते। भर्तृहरि महोदयाः अपि स्वकीये वाक्यपदीये लिखितवन्तः सन्ति अर्थप्रवृत्तितत्त्वानां शब्द एव निबन्धनम् किंच न सोऽस्ति प्रत्ययो लोके यः शब्दानुगमादृते अनुबिद्धमिव ज्ञानं सर्वं शब्देन भासते। एवं शब्दस्यार्थोपस्थापनशालितां सर्वेपि आचार्याः आमनन्ति। कुमारिलभट्टोऽपि कथयति अर्थानुकूलबुद्धेः उत्पादकत्वेन शब्दस्य ग्रहणं कर्तव्यम्। श्लोकवार्तिकम् अवलोक्यताम्। यस्मादुत्पादयत्येष यतोऽर्थविषयां मतिम्। एवं शब्दस्य माहात्म्यं वर्तते अर्थावबोधे प्रवृत्तिनिवृत्तौ च। शब्दात् अर्थविशेषस्य यज्ञानं भवति तत्र सम्बन्धः एव कारणं वर्तते। स च सम्बन्धः संकेतरूपः। अतएव अग्रे काव्यप्रकाशादिषु ग्रन्थेषु लिखितं वर्तते संकेतितः इति। संकेतितः अर्थात् शब्दशक्त्या गृहीतः अर्थः। साहित्यशास्त्रे भामह रुद्रट उद्भट प्रभृतयः ये आलंकारिकाः सन्ति ते अपि मुक्तकण्ठेन शब्दार्थयोः सम्बन्धरूपामृत्तिं स्वीकुर्वन्ति। भामहः कथयति काव्यालङ्कारे यद्यपि भामहः वृत्तीनां विवेचनं न करोति किन्तु शब्दस्य सामर्थ्यम् अङ्गीकरोति। तत्र वृत्तिविवेचनं स्पष्टतया किंवा केनापि प्रकारेण न वर्तते। असौ लिखति अर्थप्रतीतये गीतः शब्द इत्यभिधीयते। अर्थप्रतीतये अर्थात शब्दद्वारा एव अर्थप्रवृत्तिर्भवति। रुद्रटोपि स्वीये काव्यालङ्कारे कथयति ननु शब्दार्थौ काव्यं शब्दस्तत्रार्थवाननेकविधः
वर्णानां समुदायः स च भिन्नः पंचधा भवति। एवं बहुत्र वर्णितं वर्तते शब्दार्थयोः शब्दादर्थज्ञानस्य शब्दार्थज्ञाने महत्वं यद् वर्तते तद् बहुधा वर्णितं वर्तते। शब्दार्थयोर्मध्ये यः सम्बन्धः वर्तते सोऽपि बहुधा वर्णितं वर्तते। अस्य सम्बन्धस्य का आवश्यकता, वृत्तेः का आवश्यकता। अनेके पदार्थाः सन्ति, अनेके शब्दाः सन्ति, शब्दानां प्रयोगः कर्तव्यः, पदार्थानां ग्रहणं कर्तव्यमिति नहीं। नियमः वर्तते नहि सर्वे सर्वार्थवाचकाः। नहि सर्वे सर्वार्थवाचका इति नयेन शब्दार्थयोर्मध्ये कार्यकारणभावः अवश्यं कल्प्यते, अन्यथा व्यभिचारादयः दोषाः आपतिताः भवन्ति। अनेनैव अभिप्रायेण परमलघुमञ्जूषायाम् नागेशभट्टः व्याजहार तद्धर्मावच्छिन्न विषयक मन्ये इयं पंक्ति सम्यक् रूपेण न स्मर्यते, क्वचित् त्रुटिरपि भविष्यति। तद्धर्मावच्छिन्न विषयक शाब्द बुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्त विशिष्ट ज्ञानं हेतुः। अतएव नागृहीत वृत्तिकस्य शाब्दबोधः, अतएव नागृहीत वृत्तिकस्य शाब्दबोधः, अतएव च नहि गुड इत्युक्ते मधुरत्वं प्रकारतया अवगम्यते। इदं समर्थः पदविधि अस्य सूत्रस्य भाष्यम् अस्ति। तो तत्रापि लिखितं, तत्र इदमपि लिखितं वर्तते गुडादिशब्देन गुडत्वजात्यवच्छिन्नो गुडपदवाच्यः इत्येव बोधः जातिप्रकारकः। तो गुडपदे तु मधुरत्वम् अपि वर्तते, तो मधुरत्वं जातिर्नास्ति। यत्र गुड शब्दस्य उच्चारणं करिष्यते तत्र गुडत्वावच्छिन्नस्य गुडस्य बोधो भवति, मधुरत्वावच्छिन्नस्य गुडस्य बोधो न भविष्यति इति अवधेयम्। तो मधुरत्वस्य बोधः कथं स्यात्? अनुमानप्रमाणेन। तो मधुरत्वं तु गुडो मधुरः ऐक्षवत्वात् इति अनुमानरूपमानान्तर्गम्यम्। इयं पंक्ति वर्तते परमलघुमञ्जूषायाम्। अस्याः पंक्तेः संक्षेपेण सारांशं ब्रवीमि। यथा दाहं प्रति वह्निः कारणं भवति, तथैव शाब्दबोधं प्रति वृत्तिः कारणं, किन्तु सा वृत्तिः स्वरूपेण न कारणं भवति। कुतः? सर्वेषां बोधप्रसंगात्। अतएव ज्ञातायाः एव शक्तेः कारणत्वम् अंगीक्रियते। एतदर्थम् एव तद्धर्मावच्छिन्न विषयक शाब्द बुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्ति विशिष्ट ज्ञानं हेतुः इति कार्यकारण भावः सिद्धो भवति। यदि सरलीकरणार्थं तर्क संग्रहस्य सरणिम् आश्रित्य वक्ष्यते तदानीम् अस्याः पंक्तेः आशयं बोधयितुं तदा यद्धर्मावच्छिन्नं लक्ष्यं स धर्मो लक्ष्यतावच्छेदकः। एवं यो धर्मः यस्यावच्छेदकः भवति स तेन धर्मेण अवच्छिन्नो भवति। यथा घटादीनाम् अवच्छेदकाः के सन्ति? घटत्वादयः। यथा घटादीनाम् अवच्छेदकाः घटत्वादयः, अतः घटादयः तैः घटत्वादिभिः अवच्छिन्ना भवन्ति इति भवन्तः सर्वेपि विदन्ति। एवमेव अत्र यद्धर्मावच्छिन्न विषयक शाब्दबोधः अपेक्षितो वर्तते तत्र तद्धर्मावच्छिन्न निरूपित वृत्ति विशिष्ट ज्ञानं हेतुः भवति। नान्यः। तेन घटत्व धर्मावच्छिन्न
घट विषयक शाब्द बुद्धित्वावच्छिन्नं प्रति घटत्व धर्मावच्छिन्ना घट निरूपिता जावृत्ति तद विशिष्ट ज्ञानम हेतुर्भवति शाब्द बोधे। अतएव घटपदात् पट विषय को बोधो न भवति यतो हि अवच्छेदकः धर्मः तत्र निहितो भवति। एतस्मादेव घटपदोच्चारणेन पटस्य ज्ञानं न भवति एवमेव पटस्योच्चारणेन घटस्य ज्ञानं न भवति यतो हि घटत्वावच्छिन्नः घटः घटत्वावच्छिन्नः घटशब्दः घटरूपार्थे घटशब्दः संकेतितार्थं घटं बोधयति। घटशब्दस्य घटत्वावच्छिन्नस्य घटस्य संकेतः वर्तते कम्बुग्रीवादि मतिपदार्थे। अतएव घटपदात् पट विषय को बोधो न भवति। अनेनैव समान प्रकारकत्व नियमेन गुडपदम गुडत्वावच्छिन्ने शक्तम। शक्ति ज्ञाने गुडत्वस्यैव प्रकारतया भानात् गुडपदस्य गुडत्वावच्छिन्ने एव शक्तिः। पूर्वमेव उक्तं गुडपदस्य गुडत्वावच्छिन्ने एव शक्तिः न मधुरत्वावच्छिन्ने। परम लघु मंजूषायाम् एतत् सर्वं लिखितं वर्तते। साहित्यस्य छात्रः अस्मि। एतस्मात् कारणात् वृत्ति विवेचन प्रसंगे वृत्तेः का आवश्यकता वर्तते, संकेतस्य का आवश्यकता वर्तते, एतत् आवश्यकं विज्ञाय मया अत्र किमपि उच्यते। यतो हि अहं जानामि साहित्यशास्त्रे काव्यालंकारात् किंवा नाट्यशास्त्रादारभ्य आजगन्नाथं यावन्ति पुस्तकानि सन्ति तेषु पुस्तकेषु एतद् न वर्णितं वर्तते। महान् भ्रमो भवति। ये खलु अल्पधियः अथवा मंदधियः छात्राः भवन्ति ते भ्रान्ताः भवन्ति। काव्यप्रकाशे किं वर्तते? काव्यप्रकाशे प्रारंभो भवति स्याद्वाचको लाक्षणिकः शब्दोऽत्र व्यञ्जकस्त्रिधा इतः आरभ्य व्यञ्जनापर्यन्तं लिखितं वर्तते। कश्चन क्रमो नास्ति। छात्रः न विजानाति यत् अत्र संकेतितः अर्थः कः, संकेतः कः। एतत् सर्वम् अमान्तरेभ्यः शास्त्रेभ्यः प्राक्तनेभ्यः शास्त्रेभ्यः प्रसिद्धेभ्यः व्याकरणन्यायमीमांसादिभ्यः शास्त्रेभ्यः अस्माभिः अवगन्तव्यम्, ऊहः कर्तव्यः। अथ च गुरूणाम् इदं परमं कर्तव्यं भवति यत् छात्रान् स्वीय ग्रंथाध्यापनात् पूर्वं एतद् प्रपाठयेत्। इयं भूमिका वर्तते। तो प्रश्न भवतु नाम प्रश्नः समायाति यदि गुडत्वावच्छिन्नस्य गुडस्य बोधः तर्हि मधुरत्वस्य कथं ज्ञानं स्यात्? तो मधुरत्वस्य ज्ञानम् अनुमानप्रमाणेन भवति। गुडपदोच्चारणेन मधुरत्वस्य भानम् अनुमानप्रमाणेन भवति। अनुमानं द्विविधं, स्वार्थं परार्थं च। भवन्तः समेऽपि जानन्ति स्वार्थानुमाने पंचरूपोपपन्नस्य वाक्यस्य आवश्यकता न भवति, किन्तु परार्थानुमाने पंचरूपोपपन्नस्य वाक्यस्य आवश्यकता भवति। तत्र स्वयमेव लिखितम् आचार्येण आनंद भट्टेन परम प्रतिबोधयितुं यत्तु स्वयं धूमादग्निमनुमाय परम प्रतिबोधयितुं पंचावयवात्मकं वाक्यं प्रयुङ्क्ते तत्र परार्थानुमानमिति। परार्थानुमानमेव वस्तुतः अनुमानं। स्वार्थं तु स्वानुमिति हेतुः। तो तत्र अनुमानप्रकारः कीदृशः स्यात्? मधुरत्वस्य भानाय मया उक्तम् अनुमानप्रमाणेन गुडे मधुरत्वस्य ज्ञानं भवति। तदा कथं भवति? अनुमानप्रकारस्तत्र कः इति जिज्ञासायाम् अल्पीयसा वाक्येन
प्रबुध्यते। गुडो मधुरः अथवा गुडः मधुरो भवति इदं प्रतिज्ञावाक्यं। हेतुः इक्षुविकारत्वात् पंच सन्ति न, प्रतिज्ञा हेतु उदाहरण उपनय निगमनानि इमानि पंचवाक्यानि। तो गुडो मधुरः भवति इति प्रतिज्ञा इक्षुविकारत्वात् तत्र मूले लिखितं वर्तते ऐक्षवत्वात्, इक्षोः विकारम् ऐक्षमम्। उदाहरणं गृह्यतां, जो जो मधुरत्वाभावं व्यतिरेक रूपम् उदाहरणं वर्तते, अन्वय रूपम् उदाहरणं कथं न इति विज्ञाः स्वयमेव विदां कुर्वन्तु। यतोहि अत्रैव सर्वः कालः लगिष्यति, तदानीम् अग्रे कथं वयं चलिष्यामः। जो जो मधुरत्वाभावान् स स इक्षुविकारत्वाभावान् यथा पिचुमन्दः इदं प्रतीपम् उदाहरणं वर्तते। पिचुमन्द इत्युक्ते निबौड़ी इति, निबौड़ी नीम का जो फल होता है उसको पिचुमंद कहते हैं। तो जो व्यतिरेकम उदाहरणं वर्तते, जो जो मधुरत्वाभावान् स स इक्षुविकारत्वाभावान् यथा पिचुमन्दः। उपनयः उपसमीपे आनयनम् उपनयः, न चायं तथा कटुः तस्मात् तथा गुडो मधुरः इति निगमनम्। एवं गुडे मधुरत्वस्य पंचरूपोपन्नेन अनुमान प्रमाणेन भानं भवति, न तु प्रकारतया। प्रकारस्तु जातिः भवति, गुडस्य प्रकारः जातित्वात् गुडत्वम् एव न मधुरत्वम्। थोड़ा पानी पिलाना भाई हमको। तो अमुष्य कार्य कारण भावस्य फलमस्ति यद विशेष्य विशेषण भाव व्यत्यासेन एतस्य एकम अपरम फलमिदम अस्ति यस्य पुंसः व्यत्यासेन विपरीततया विशेष्य विशेषणयोर ज्ञानं जातं तस्य पुंसः मनसि घटत्वावच्छिन्नस्य घटस्य ज्ञानं न स्यात्। यथा विशेष्य विशेषण भाव व्यत्यासेन गृहीत शक्तिकस्य पुंसः घटपदात् घटत्व विशिष्टस्य घटस्य बोधः न स्यात्। घटत्व विशिष्टस्य घटस्य बोधः न स्यात्। तद वारणाय नागेश भट्टेन तत्र मूल सूत्रे तद्धर्मावच्छिन्नेति पदं दत्तम्। ज्ञाने वैशिष्ट्यंच स्वविषयकोद्बुद्ध संस्कार समानाधिकरण्य स्वाश्रय पद विशेष्यकत्वो भय संबंधेन भवति इति सर्वैः बोध्यम्। अतएव न अगृहीत वृत्तिकस्य न वा विस्मृत वृत्तिकस्य नापि तत्पदम अजानतः नापि घटपदाश्रयत्वेन उपस्थितस्य आकाशस्य नापि जनकतया उपस्थितस्य चैत्रादेः बोधो भवति। एवं संक्षेपेण वृत्ति का तथा च शास्त्रेषु वाङ्मये च वृत्तेः आवश्यक किं प्रयोजनम् इत्येतत् सर्वं मनसि निधाय अत्यन्तं संक्षेपेण एतावत् पर्यन्तं भणितम्। इदानीं प्रश्नः समायाति वृत्तेः कति भेदाः। महान् संरम्भः वर्तते भेद विषये। वर्तते अनया करणार्थकात् यदि तीन प्रत्ययेन निष्पाद्यते तदानीं वृत्ति वर्तते अनया इति वृत्तिः। इदं तु भवन्तः जानन्ति यत् व्याकरण न्याय मीमांसाः
इति त्रीणि एव शास्त्राणि पदार्थ विचारणायाम अथवा प्रमेय प्रमाणादि पदार्थ विचारणायाम महत्वपूर्णानि सन्ति। इमानि एव शास्त्राणि मनसि निधाय साहित्यशास्त्रं स्वीकरिष्यामः। तत्र पदज्ञाः ये वैयाकरणाः सन्ति ते द्वे वृत्ति स्वीकुर्वन्ति, शक्ति व्यंजना इति। वाक्यज्ञाः शक्ति तात्पर्य लक्षणा इति। वाक्यज्ञ इति कथनेन मीमांसकाः। मीमांसकेषु संप्रदाय द्वौ संप्रदायौ, एकः अभितान्मयवादी अपरः अन्विताभिधानवादी। ये काव्य प्रकाशे तात्पर्यार्थे सुखे सुचित इत्यादिकं लिखितं वर्तते। एतस्मात् कारणात् सर्वेपि प्रायशः जानन्ति अभितान्मयवादम् अन्विताभिधानवादं, परन्तु एतदपि अवधेयं यत् अन्विताभिधानवादः नैयायिकानां सुपज्ञः विचारो न, मीमांसकानां सुपज्ञः विचारो नास्ति। न्यायशास्त्रीयेषु ग्रन्थेष्वपि आदिमम् इदं प्रवचनं वर्तते। अयं सिद्धान्तः वर्तते, न केवलं मीमांसकेषु प्रथितं। पूर्वं नैयायिकाः अपि अभितान्मयवादं स्वीकृत्य विचारं कृतवन्तः आसन्। अतः मीमांसकानां विचारः इति सर्वेपि टीकाकाराः लिखन्ति, विद्वांसः अपि विवदन्ते। तत् मह्यं न समीचीनं प्रतिभाति। तो वाक्यज्ञेषु शक्तिस्तात्पर्य लक्षणा इति अभितान्मयवादिनः भट्टमतानुयायिनः स्वीकुर्वन्ति। ये अन्विताभिधानवादिनः प्रभाकराः या प्राभाकराः सन्ति, ते शक्ति लक्षणा इति द्वे एव वृत्ति अंगीकुरुते। एवं प्रमाणज्ञाः ये नैयायिकाः सन्ति, ते तु स्पष्टमेव शक्तिं स्वीकुर्वन्ति लक्षणाम् इति द्वे एव वृत्तिं स्वीकुर्वन्ति। वैयाकरणाः चलति, वैयाकरणाः लक्षणाम् अभिधां तु स्वीकुर्वन्ति, किन्तु लक्षणाम् उपहसन्ति। लक्षणाया कृते गौणी शब्दस्य प्रयोगं कुर्वन्ति, जघन्या शब्दस्य प्रयोगं कुर्वन्ति। ते लक्षणां गौणी जघन्या इति आमनन्तः आरोपित शक्यतावच्छेदक रूपेण तीन अर्थान् स्वीकुर्वन्ति। लक्षणाम् अब एतेन इदं स्पष्टं भवति यत् ते अपि प्रकारान्तरेण अथवा नामान्तरेण लक्षणां स्वीकुर्वन्ति। जघन्याम् एव ब्रुवन्तु नाम। एतस्मादेव एकः अर्थः भवति शक्यः वाच्यः, अपरः अर्थः भवति लक्ष्यार्थः। तं लक्ष्यार्थं ते आरोपित शक्यतावच्छेदक रूपेण स्वीकुर्वन्ति। एवं शक्यः आरोपित शक्यः व्यङ्ग्यश्चेति इति त्रयः अर्थाः। शब्दः अपि त्रयः, शक्यः शक्तः शब्दः, शक्यः शब्दः, अशक्यः एव आरोपित शक्यार्थः इति मन्तव्यम्। अव्यञ्जकः शब्दश्च। एवमेव वृत्तिविषयेपि शक्तिं गौणीं व्यञ्जनाम् इति तिस्रः वृत्तिः स्वीकुर्वन्ति। मीमांसकेषु
अभितान्वयवादिनः अन्विताभिधानवादिनः इति द्वौ संप्रदायौ ते आहत्य अभिधा तात्पर्य लक्षणा इति तिस्रः वृत्तयः तेषां मते सन्ति। चर्चा आयाति एतेन तृतीयवादः वृत्तितृतीयवादः वृत्तिद्वितीयवादश्च पूर्वतः एव प्रसिद्धो वर्तते। व्याकरण न्याय मीमांसादिषु शास्त्रेषु या गवेषणा वृत्ति विषये वर्तते तदनुसारेण केवलं नैयायिकः वृत्तिद्वितीयवादी वर्तते। मीमांसकेषु यदि तात्पर्यं वृत्तिं तात्पर्या इति कथयन्ति किन्तु वर्तते तात्पर्यं तुलाधृतम् इति दशरूपके धनंजयः। तो शक्ति तात्पर्य लक्षणाः इति तिस्रः वृत्तयस्तत्रापि सन्त्येव। वैयाकरणाः लक्षणामपि आरोपितशक्यार्थरूपेण स्वीकुर्वन्त्येव। एतस्मात् तदनुसारेणापि शक्तिः लक्षणा व्यंजना इति तिस्रः वृत्तयः। तो शक्तितृतीयवादिषु अथवा वृत्तितृतीयवादिषु वैयाकरणाः मीमांसकाः सन्ति, नैयायिका पुनः वृत्तिद्वितीयवादिनः। आगम्यतां साहित्यविषये साहित्यशास्त्रे किञ्चित् विचारयामः। आमूलचूलं यदि गवेषणा क्रियते साहित्यशास्त्रे तदानीं नाट्यशास्त्रं प्रथमं। वस्तुतः नाट्यशास्त्रं साहित्य संबंधी शास्त्रम् एव केवलं नास्ति, तत्र संगीत संबंधी अपि विवेचनं वर्तते। अथापि अस्माकं पितामह कल्पाः ते सन्ति नाट्याचार्या भरतमुनयः। एतस्मात् यत्किमपि विचारयामः तद् भरतमुनिम् आश्रित्य एव विचारयामः। यतोहि तेन यदि रसस्वरूपं लिखितं न स्यात् तदानीं वयं तु अत्यन्तं दरिद्राः भविष्यामः। दरिद्राः किन्तु तेन यत् विभावानुभाव व्यभिचार्य संयोगात् रसनिष्पत्तिः इति सूत्रं लिखितं तत् सूत्रम् अंगीकृत्य एव इदानीं पर्यन्तम् आचार्याः रसं विचारयन्ति। वयमपि पठामः, कृतकृत्याः भवामः। अतः भरतमुनिः अस्माकं समेषां साहित्यशास्त्रीयाचार्याणां छात्राणां च पितामहः। अतः साहित्यशास्त्रे भरतमुनिः वृत्तिपदेन अभिधां लक्षणां न स्पृशति। पूर्वं मया उक्तं भारती कैशिक इत्यादि वृत्तयः सन्ति, ताः एव वृत्तिपदेन भरतमुनिः निजगाद। भामहः शब्दार्थौ परिकीर्तयन् अपि शब्दार्थौ सहितौ काव्यम् इति तु सुप्रसिद्धम् एव वर्तते, भवन्तः जानन्ति। भामहः शब्दार्थौ परिकीर्तयन् अपि वृत्तिविषये वृत्तिविभागविषये वा मौनम् आलम्बते। असौ केवलम् एतदेव वक्ति तद्दुस्तरं वर्त्म। वृत्तिविवेचनं दुस्तरं वर्तते। अथ च पुनः ब्रवीति के शब्दा किंच तद्वाच्यम् इत्यहो वर्त्म दुस्तरम्। ओहो, के शब्दा किंच तद्वाच्यम् इत्यहो वर्त्म दुस्तरम्। उत्तरार्धः न स्मर्यते। पुनश्च तत्रैव कथयति प्रतीतिरर्थेषु यतस्तं शब्दं ब्रुवते परे। महत्वपूर्णं वाक्यमिदं। प्रतीतिरर्थेषु यतः यस्मात् शब्दात् अर्थेषु प्रतीति अर्थानां ज्ञानं भवति तत्र
कारणं वर्तते शब्द एव। उद्भट वामनौ अपि वृत्त विषये मौनम आकलितौ, परंतु पदार्थ दोष निरूपण प्रसंगे वामनाचार्यः एकं सूत्रम आटीकितवान्, एकं सूत्रम निक्षिप्तवान्। वक्रोक्त्यलंकारस्य लक्षण निर्मित्या ज्ञायते यदसौ वामनः अभिधां लक्षणांच इति वृत्तिद्वयं स्वीकरोति। एवमेव वक्रोक्त्यलंकारस्य अवतरणिकायामपि असौ गौणी लक्षणायाः सत्तां पृथक्त्वेन करोति। तत्र सूत्रं वर्तते लाक्षणिका सभ्यान्वितं लक्षितं यथा च गौणस्य अलंकारत्वं तथा लाक्षणिकस्यापि इति दर्शयितुम् अग्रे पुनः कथयति। नहीं, तस्मात् पूर्वमेव कथयति सादृश्य लक्षणात् वक्रोक्तिः। एवं वामनाचार्यस्य मतेन वृत्ति विषये यदि ऊहः क्रियते तदानीम् इदं सुस्पष्टं भवति यद् वामनाचार्यः अभिधां गौणीं पृथक्त्वेन लक्षणाम् इति वृत्तित्रयं अंगीकुरुते। तदनुसारेण वाचकः वाचकः शब्दः, गौणोपस्थापकः शब्दः, लक्षकश्च शब्दः इति त्रीन् शब्दान् अपि अंगीकरोति। यदि त्रयः वृत्तयः, त्रयः शब्दाः, तदानीम् अर्थः अपि त्रयः इति वाच्य गौणः, वाच्यः गौणः लक्ष्यः इति त्रयः अर्थः। रुद्रटेन वृत्तयः न चर्चिताः, किन्तु एकं महत्वपूर्णं वर्तते, असौ वृत्ति विषये बहुवचनस्य प्रयोगं करोति। तेन बहुवचन प्रयोगेण अहम अनुमिनोमि, अन्येपि अनुमिन्वन्ति यत् रुद्रटाचार्योऽपि वामनवत् वृत्तित्रयवादी वर्तते। तत्र लिखितं वर्तते वाक्यं तत्राभिमतं परस्परं सव्यपेक्षं वृत्तीनाम्। अत्र बहुवचन प्रयोगः। अर्थं पुनः रविधानवान् प्रवर्तते यस्य वाचकः शब्दः। एवं ध्वनियुगे यदि वयम् आगच्छामः एतस्य आवश्यकता नास्ति, इदम् ऐतिह्यं विवेचनं भविष्यति। भामहाचार्यादारभ्य रुद्रटाचार्यं यावत् प्रायशः उपलब्धाः पंच आचार्याः सन्ति। द्वौ टीकाकारौ वर्तेते। एवं सप्त अस्माकं गुरुचरणाः आचार्यरेवा प्रसाद द्विवेदिनः साहित्यशास्त्र समुच्चय नाम कानि पुस्तकानि साहित्यशास्त्र समुच्चय इति अभिधानेन प्रायशः समेषां साहित्यशास्त्रीय ग्रन्थानां सम्पादनं कृतवन्तः। तेन सम्पादनेन अस्माकं साहित्य जगतः महानुपकारः स्यात् इति अहम् अवैमि। सम्पूर्णं कृष्णम् अपि साहित्यशास्त्रीयं तत्त्वम् एकत्र सन्निहितं तेन महर्षिणा आचार्य द्विवेदिना। ततः एव सौविध्यं भवति यदा अहं निर्दिष्टः आसं यद् व्याख्यानं भवतः अपेक्षितं स्यात् तदानीं तानि एव पुस्तकानि अस्वस्थः अपि तानि अहं पुस्तकानि आलोड्य किमपि पिपठिषं तदनुरोधेन अहं वच्मि। तो आनंदवर्धनाचार्यः नवम शतके
ध्वनिवादस्य संस्थापकः इति भवन्तः समेपि जानन्ति। असौ आनन्दवर्धनाचार्यः अभिधालक्षणाव्यञ्जनेति वृत्तित्रयवादे निरर्गलः, कश्चन सन्देहो नास्ति। परं यथा मम्मटाचार्येण तिस्रः वृत्तयः इत्यादि इत्यादि अन्येनापि आचार्येण लिख्यते, तथा तेन कुत्रापि लिखितं न लिखितं, किन्तु वर्णनायाम् अवाप्यते यत् अस्माकं ध्वनिप्रस्थापनाचार्यः आनन्दवर्धनः अभिधालक्षणाव्यञ्जनाख्याः तिस्रः शक्तिः स्वीकरोति, तो तिस्रः वृत्तयः स्वीकरोति। किन्तु आनन्दवर्धनाचार्यः अभिधां स्वीकरोति, लक्षणां स्वीकरोति, व्यञ्जनां स्वीकरोति। एतस्य स्पष्टीकरणं तदा जायते यथा भगवत्पादाभिनवगुप्त महोदयाः लोचनेन अस्माकं समेषां लोचनोन्मीलनं व्यधात्। तत्र लिख्यते, एकत्र पृष्ठसंख्या अस्माभिः न स्मर्यते, केवलं प्रतीकरूपेण प्रारम्भिकम् अक्षरं लिखितवान् अस्मि। वाचकशक्तिनिबन्धनम् एकत्र लिखितम्, अपरत्र क्वचित् लिखितं प्रकरणाद्यवच्छेदेन व्यञ्जकत्वम्, एकत्र च लिखितम् उपचरितशब्दवृत्त्या। आभिः पंक्तिः, कस्य पंक्तिः? आभिः अभिनवगुप्तपादाचार्येण कृतायाः लोचननाम्न्याः टीकायाः आभिः पंक्तिः प्रतीयते यत् आनन्दवर्धनाचार्यः वृत्तित्रयवादी वर्तते। इदं मदीयं कथनम् उपहासाय स्यात्, यतोहि सुप्रसिद्धं वर्तते, अथापि अहं वदामि प्रसंगेन सर्वं वक्तव्यं भवति। यत् महत्वपूर्णम् अहं वदामि तदिदमस्ति, आनन्दवर्धनाचार्योऽपि वृत्तित्रयवादं शब्दतः लिखति। प्रथमे एव उद्योते तेन लिखितं ते तत्राभिधा तात्पर्य लक्षणाभ्यो व्यापारान्तरेण गम्याः। एतस्य को अभिप्रायः लिखति, ते च अभिधा तात्पर्य लक्षणाभ्यो व्यापारान्तरेण गम्याः, अर्थात् व्यङ्ग्यार्थस्य प्रतीतये नाभिधा शुशका न च लक्षणा शुशका न वा तात्पर्यं शुशकम्, अपितु एतेभ्यः त्रिभ्यः वृत्तिभ्यः पृथक् रूपेण वेद्यमाना या व्यञ्जना नाम्नी वृत्ति वर्तते, तयैव वृत्त्या व्यङ्ग्यार्थस्य बोधः सर्वैः अपि सामाजिकैः कर्तव्यः। एतेन सुस्पष्टं भवति यत् आनन्दवर्धनाचार्यः अभिधां स्वीकरोति, तात्पर्य पूर्वतः प्रचलितां तात्पर्य नाम्नीम् अभितान्वयवादिनां तात्पर्यम् अपि स्वीकरोति, लक्षणामपि स्वीकरोति, अथ च व्यञ्जनामपि स्वीकरोति। अत्र किमपि विशिष्टं वर्तते। वयं ब्रूमः कति वृत्तयः, तदानीं वयं झटित्येव वदामः। अध्यापकाः अपि वदन्ति छात्राणां का कथा, अभिधा लक्षणा व्यञ्जना तात्पर्या नहीं। लक्षणायाः प्राग्वर्तिनी वृत्ति वर्तते तात्पर्या। प्रमाणं चात्र वर्तते आनन्दवर्धनाचार्यस्य वाक्यं, ते च अभिधा तात्पर्य लक्षणाभ्यः। तो अभिधा सर्वैः अंगीकृता वृत्ति वर्तते।
अभिधाम अभितान्मयवादिनः स्वीकुर्वन्ति ते तात्पर्यम् अपि स्वीकुर्वन्ति। अतः अभिधायाः अनन्तरं तात्पर्यस्य महत्त्वं। लक्षणायाः विषये विवादो वर्तते। वैयाकरणाः तथा रूपेण तेन रूपेण लक्षणां न स्वीकुर्वन्ति। अतः लक्षणा तृतीयकोटौ गता। एतदपि रहस्यात्मकं वर्तते। ते च अविधा तात्पर्यलक्षणाभ्यो व्यापारान्तरेण गम्या इति उपलभ्यते। एतेन ज्ञायते यत् अस्माकम् आनन्दवर्धनाचार्योऽपि वृत्तित्रतयवादी। काव्यजगति कुन्तकः ध्वनिविरोधित्वेन सुप्रसिद्धः। परमसौ अपि तृतीयवादं स्वीकरोति, किन्तु व्यञ्जनायाः स्थाने वक्रोक्तिम् असौ स्वीकरोति। महिमभट्टः अस्माकं व्यक्तिविवेकनामकस्य ग्रन्थस्य रचयिता। तद्विषये भवन्तः जानन्ति, पठनपाठने प्रायशः सर्वत्र वर्तते। तत्र महिमाचार्यः केवलम् अभिधाम् एव स्वीकरोति। अत्यन्तं महत्वपूर्णं विवेचनं वर्तते प्रथमे उद्योते, द्वितीयेपि वर्तते, किन्तु अत्यन्तं शब्दविषये यादृक् वर्णनं कृतं महिमाचार्येण तादृक् अन्यत्र अलभ्यम्। तो महिमाचार्यः केवलाम् अभिधां वृत्तिं स्वीकरोति, लक्षणां व्यञ्जनाञ्च अनुमानान्तर्गतम् एवाङ्गीकरोति। अनुमानेन्तरभावं सर्वस्यैव ध्वनेः प्रकाशयितुं तत्र लक्षणायाः विवेचनं नास्ति, किन्तु अग्रे यदा चलामः व्यक्तिविवेकान्तर्गते तदानीं लक्षणामपि असौ अनुमाने एव अन्तर्भावयति। तो महिमाचार्यः केवलम् अभिधामादधानः लक्षणां व्यञ्जनाञ्च अनुमाने एव अन्तर्भावयति। वाग्देवतावतारो मम्मटाचार्यः। वस्तुतः मम्मटाचार्यः साहित्यजगति सुमेरुः इव वर्तते। अनेन सूत्रात्मकम् अहं तु कथयामि काव्यप्रकाशः साहित्यजगतः पाणिनीय अष्टाध्यायी इव वर्तते। रसगंगाधरश्च भाष्यं वर्तते। तो महिमा मम्मटाचार्यः अभिधां लक्षणां व्यञ्जनां मुक्तकण्ठेनाङ्गीकरोति। तदेवं प्रायशः तिसृषु वृत्तिषु समुपस्थितासु सर्वासां वृत्तीनाम् आधारभूता अभिधा वर्तते इति भवन्तः जानन्ति। अभिधा यदा अर्थं करोति, शब्दार्थयोः सम्बन्धरूपा अभिधा यदा अर्थं करोति, संकेतितम् अर्थम् उपस्थापयति, तदानीं मुख्यार्थबाधो भवति, तदा लक्षणा प्रवृत्ता भवति। अतः लक्षणायाः अपि आधारः अभिधा। किंच व्यञ्जनाविषये तु भवन्तः जानन्त्येव, अभिधा मूला व्यञ्जना, लक्षणा मूला व्यञ्जना। अभिधा मूलं यस्याः सा अभिधा मूला व्यञ्जना। अतः सर्वासां वृत्तीनाम् आधारभूता अभिधा वर्तते। अथ च आमूलचूडं यावन्तः आचार्याः अभूमन् भविष्यन्ति च ते अभिधां स्वीकरिष्यन्ति एव। अभिधामन्तरेण कस्याचित् गतिर्नास्ति। अतः अभिधा अत्यन्तं प्रधानीभूता वृत्ति वर्तते। अतोऽहमपि अभिधामेव प्रथमम् उपस्थापयामि। डॉक्टर राजकुमार महोदयस्य आदेशोऽपि वर्तते। वाट्सअप इत्यत्र लिखितम् अपि आसीत् अभिधावृत्तिविमर्शः। अहं तु
किंचित लज्जे यत् एतावत् पर्यन्तं केवलं भूमिकायाम् एव मदीयः कालः व्ययो जातः, मदीयः कालः अपगतः, अथापि किमपि अभिधावृत्तये ब्रवीमि। अभिधा आंग प्रत्यय वर्तते। अभि उपसर्ग पूर्वकात् धा धातु, धारण पोषणार्थकात् धा धातु, धृंग धारणे। आतश्चोपसर्गे इत्यनेन सूत्रेण आंग प्रत्ययो भवति, तदानीम् अभिधा इति पदं निष्पद्यते। वाच्यार्थोपस्थापिका वृत्तिः अभिधा वर्तते। अत्र किमपि विशिष्टं नास्ति, भवन्तः विदां कुर्वन्तु। वाच्यार्थोपस्थापिका वृत्तिः अभिधा। अभिधीयते अर्थः अनया इति कर्मणि प्रत्ययः, अथवा अभिदधाति अर्थं या कर्तरि प्रत्ययः अपि कर्तव्यः इति अभिधा। इयञ्च पूर्वतनैः आचार्यैः प्राक्तनैः आचार्यैः शक्तिपदेनापि अभिहिता। नैयायिकाः शक्तिस्वरूप विवेचन प्रसंगे शक्तिश्च पदेन सह पदार्थस्य संबंधः स च अस्मात् शब्दादयमर्थो बोधभ्यः इति स्परेच्छारूपः वर्तते नैयायिकानां मतेन। मने नैयायिकाः कथयन्ति शक्तिश्च पदेन पदार्थस्य सम्बन्धः, शब्दार्थयोः यः सम्बन्धः वर्तते, वस्तुतः इमौ द्वौ सम्बन्धिनौ, शब्दः सम्बन्धी अर्थः सम्बन्धी, अयोर अनयोर मध्ये धर्मरूपेण विद्यमानः यः कश्चन अभिधाख्यः सः सम्बन्धः अर्थात् वृत्ति सम्बन्धः। यदा संकेतितम् अर्थम असौ संबंधः उपस्थापयति तदानीम् अभिधाख्यः संबंधः इति। अत्र ईश्वरेच्छा इत्यत्र अत्र मतद्वयं वर्तते। केचन कथयन्ति ईश्वरेच्छा शक्तिः वर्तते, अन्यव्याः नैयायिकाः कथयन्ति केवलम् इच्छैव शक्तिः वर्तते। ईश्वरेच्छा किन्तु अनयोर मध्ये महान् भेदो नास्ति, महान् मतभेदः न वर्तते, अल्पं मतभेदः वर्तते। ईश्वरेच्छा इत्यत्र किंचिन मतभेदेन प्राचीनाः ईश्वरेच्छां पदार्थबोधे कारणम् इति कथयन्ति, अन्यव्याः केवलम् इच्छायाः एव कारणत्वम् अङ्गीकुर्वन्ति। यादृच्छिकाः ये शब्दाः सन्ति दिट्ठडवित्थादयः, तत्र एव अनयोः ईश्वरेच्छा इच्छायाः विधाने मतभेदः वर्तते। प्राचीनाः कथयन्ति ईश्वरेच्छा एव तत्रापि कारणम्, यतो हि पूर्वतः लिखितं वर्तते एकादशे हनि पितास्य नाम कुर्यादिति। एवं भूतात् शास्त्रवचनात् ईश्वरेच्छाम् एव कल्पयन्ति प्राचीनाः। नव्या कथयन्ति नहीं, तत्र इच्छा एव कारणं वर्तते, महान् विवादो वर्तते। अथ च नैयायिकाः इदमपि ब्रुवते यद् वैयाकरणानां या नदी संज्ञा वर्तते, घी संज्ञा वर्तते, जचि भ्रम भ संज्ञा वर्तते, एते भ्रमजनकाः। कुतः लोकेषु प्रसिद्धाः न सन्ति। अहं वैयाकरणान् न उपहसामि, यतो हि सर्वेषां शास्त्राणाम् आधारभूतं व्याकरणम् एव वर्तते, किन्तु जनमतं वर्तते तत् उपस्थापयामि। घी संज्ञा, घी पदेन वयं सर्पिः जानीमः, गुण संज्ञा, वृद्धि संज्ञा,
तो लोके प्रसिद्धि वैकल्यात् वैयाकरणानाम् इमाः संज्ञाः भ्रमजनिकाः इति कथयन्ति। एवं निष्कर्षरूपेण यदि विचारयामः तदानीं नैयायिकानां मतेन इयम् इच्छा द्वाभ्यां प्रकाराभ्यां शास्त्रेषु प्रचलति। एकः प्रकारः अस्ति अस्मात् शब्दाद् अयमर्थो बोधव्यः। अत्र अवधानं विधेयम् अस्मात् पदात् अयमर्थो बोधव्यः अथवा अस्मात् शब्दात् किमपि वक्तव्यं। शब्दम् अपि पदत्वे नाङ्गीकुर्वन्ति नैयायिकाः। वैयाकरणाः तु शब्दपदयोर्मध्ये भेदं कुर्वन्ति इति भवन्तः जानन्ति, किन्तु नैयायिकाः केवलं शक्तं पदम् इति कथयन्ति। एतस्मात् शब्दः अपि पदवाच्यं। तस्मात् पदादयमर्थो बोधव्यः इत्याकारिका शब्द प्रकारिका अर्थ विशेषिका अस्मात् पदात् अयमर्थो बोधव्यः। अत्र किमपि वक्तव्यम् आसीत् परन्तु समयः सञ्जातः। अस्मात् पदात् अयमर्थो बोधव्यः अत्र वर्तते शब्द प्रकारिका अर्थ विशेषिका। भ्रांता भवन्ति अयं शब्द प्रकारिका अर्थ विशेषिका कथम उच्यते। तो यतोहि यस्मात् शब्दाद् अयमर्थो बोधव्यः इदं यद् वाक्यं वर्तते तत्र बोधव्यः इति क्रियया कस्य सम्बन्धः। शब्दाद् इत्यस्य सम्बन्धः नास्ति, अर्थस्य सम्बन्धः वर्तते। तो अर्थस्य सम्बन्धः वर्तते। प्रथमान्त मुख्य विशेषक शाब्दबोधः भवति नैयायिकानां मतेन। अर्थात् अर्थः विशेष्यः तस्मिन् अर्थे तिष्ठति विशेष्यता और शब्दः विशेषणम् अर्थात् प्रकारः। एतस्मादेव अस्मात् शब्दादयमर्थो बोधव्यः इति यदा वक्ष्यते तदानीं शब्दः विशेषणीभूतः अर्थश्च विशेषीभूतः अथ शब्द प्रकारकोऽर्थ विशेषकः। यदि इदं पदम् अमुम् अर्थं बोधयतु तर्हि बोधयतु इत्यस्य सम्बन्धः केन पदेन। पदं तत्र विशेष्यं भविष्यति अर्थम् इति विशेषणं भविष्यति। तो तादृशे तत्र वाक्यार्थे अर्थ प्रकारिका शब्द विशेषिका इति उच्यते। तो भवतु एतद् विज्ञानार्थम् उक्तं। भवन्तस्तु सर्वं जानन्त्येव। अहं स्वकीयं ज्ञानम् उक्त्वा भवतां पुरस्तात् स्वं प्रामाणितं करोमि यत् अहमपि किमपि जानामि। एवं तो भवन्तः विद्वांसः सन्ति सम्पूर्णमेव राष्ट्रं शृणोति। राष्ट्रे बहवः विद्वांसः सन्ति। अहं तो अल्पज्ञः छात्रकल्पः। पदेन किं भवति। अहम् अस्मि विभागाध्यक्षः किन्तु ज्ञानं तु अल्पमेव वर्तते। न किमप्यधीतम् अल्पमेव ज्ञातं। यदि बहूनि जन्मानि स्युः तदानीं एकस्य शास्त्रस्य नहीं शास्त्रेषु एकस्य ग्रंथस्य सम्यक् ज्ञानं स्यात्। प्रकरणान्तरं न भविष्यति। गोविंद भट्ट नामकः एकः विद्वान् आसीत् जो हि काव्य प्रकाशोपरि काव्य प्रदीप नाम्नीं टीकां व्यरचयत्। तस्य वैदुष्यम् अवलोक्य केनापि पृष्टं कानि शास्त्राणि अधीतानि तेन उक्तं केवलं काव्य प्रकाशः। केवलं काव्य प्रकाशः नहीं एवं भवितुं न अर्हति। केवलं काव्य प्रकाशम् अधीत्य भवान् ईदृशो विद्वान्। तदा गोविंद भट्टेन उक्तं
केवलम काव्य प्रकाश तदनुसंधानेन सर्वाणि शास्त्राणि। अर्थात काव्य प्रकाशे संपूर्णमेव शास्त्रम वर्तते। काव्य प्रकाशोपि सम्यक्तया अहम न काव्य प्रकाशम अपि सम्यक्तया अहम न जानामि, यत् किमपि जानामि तद् भवतां पुरस्तात् उपस्थापयामि। तो संपूर्णस्य न्यायशास्त्रस्य अभिधा संबंधिनी या चर्चा वर्तते तत्र नैयायिकाः अस्मात् शब्दादयमर्थो बोधव्यः इत्याकारिकां शब्द प्रकारिकां अर्थविशेषिकां और इदं पदममुमर्थं बोधयतु इत्याकारिका अर्थ प्रकारिका शब्द विशेषिका या ईश्वरेच्छा वर्तते, या ईश्वरेच्छा वर्तते तादृशेश्वरेच्छा रूपः एव संकेतः अभिधा पदार्थः। अयं सिद्धान्तः नैयायिकानां मतेन अर्थविशेषिका नैयायिकानां मतेन अस्मात् पदादयमर्थो बोधव्यः इदं पदममुमर्थं बोधयतु एवं भूतः ईश्वरेच्छा रूपः जः संकेतः स एव अभिधा पदार्थो वर्तते। अब इसमें बड़ा झगड़ा है। अब वैयाकरणों ने उसको कहा कि नहीं तुम ठीक नहीं कह रहे हो, तो इसी तरह तो कोई ठीक नहीं कह देगा ना। हमने कोई बात कही और आप कह दें कि नहीं गलत बोल रहे हैं, तो ये अच्छी बात नहीं है। उसमें तर्क जुक्ति दीजिए कहाँ गलती मेरी हुई। तथैव यदा नैयायिकाः ईश्वर संकेतम अभिधात्वेनांगीकृतवन्तः तदानीं वैयाकरणाः आंदोलिताः संजाताः। ते अब्रुवन् नहीं भवतः मतं समीचीनं नास्ति, भवतः मतं समीचीनं नास्ति। कुतः? कारण वर्तते वैयाकरणाः मीमांसकाश्च बोध्यबोधकभावं संकेतम् आमनन्ति। बोध्यबोधकभावं वाच्यवाचकभावं वा ते कथयन्ति ईश्वरेच्छा एका वर्तते अथ च नित्याधारे विद्यमानत्वात् नित्या वर्तते। तो ईश्वरेच्छायाः एकत्वात् नित्यत्वात् च यदि इदं कम्बुग्रीवादिमत् पदार्थः घटपदेन विधीयताम् एवं यदि स्यात् तदानीं घटपदेन पटस्यापि बोधः भविष्यति। घटपदाभिधात्वेन विवेक्षिता ईश्वरेच्छा घट इव पटेपि विषयता संबंधेन तिष्ठति। अतः पटस्यापि घटपदवाच्यता प्रसंगः आगच्छेत्। यतो हि ईश्वरेच्छा एका नित्या च वर्तते तो विषयता संबंधेन यथा घटे तथा पटेपि सा स्थास्यति। अतः ईश्वरेच्छा न शक्ति। संक्षेपे न ब्रवीमि। अस्याः शंकायाः समाधाने नैयायिकाः ब्रुवते किं भो अनेनैव व्यग्रो जातो भवान् तादृशेषु स्थलेषु उपाधिना कार्यं सिद्ध्यति। तादृशेषु स्थलेषु घटपदजन्य बोध विषयतावान् घटो भवतु पटपदजन्य बोध विषयतावान् पटो भवतु। अनेन प्रकारेण घटादिरूपं वस्तु विशेषम उपाधिकृत्य ईश्वरेच्छायाः तत्पदाभिधात्वं स्वीकर्तव्यम्। तो व्यभिचारः न भविष्यति। अर्थात
एकापि ईश्वरेच्छा एकापि नित्यापि ईश्वरेच्छा उपाधि भेदेन भेद्यते। अस्माद्धेतु घटोपहिता ईश्वरेच्छा घटमात्रे पटोपहिता ईश्वरेच्छा च पटमात्रे विषयतया तिष्ठेत्। तथा च पटादीनां घटपदवाच्यता प्रसंगः घटादीनां पटपदवाच्यता प्रसंगः न समागमिष्यति इति ते नैयायिकाः समादधति। वैयाकरणाः पुनः आक्षिपन्ति। ते कथयन्ति यथा ईश्वरेच्छा सर्वविषयिणी नित्या एका विद्यते तथैव ऐश्वरं ज्ञानमपि एकं नित्यं सर्वविषयकं वर्तते। अतः इच्छावत् ज्ञानस्यापि अभिधात्मं कुतो नोक्तम्। एवं भूतायां जातायां विप्रतिपत्तौ विनिगमनाविरहाद उभयोरपि ईश्वरेच्छा ईश्वरीय ज्ञानयोः अभिधात्मं भवद्भिः अवश्यमेव स्वीकरणीयम् इति ते कथयन्ति। अनेन किं स्यात् गौरवापत्तिः स्यात्। अस्मात् कारणात् अन्यापि कोटयः सन्ति किन्तु विरमामि। अस्मादेव कारणात् पदार्थान्तरम एव शक्तिः इति स्वीकरणीयम्। वाच्यवाच्यका भावा परपरजाया बुद्धिबोधका बोधक भावा परपरजाया एव शक्ति स्वीकरणीया। ईश्वरेच्छा शक्ति न स्यात् इति मीमांसकानां सरणिं विच्छिद्य वैयाकरणाः एतत् स्वीकुर्वन्ति। किन्तु वैयाकरणानामपि पक्षे सन्ति विप्रतिपत्तयः नैयायिकानां। यदि कदाचित् समयः स्यात् अवसरं लभेय यदि कदाचित् अवसरं लभेय तदा वैयाकरणानां सरणिम् उपस्थाप्य अस्माकं वाग्देवतावतारभूतो मम्मटाचार्यः यस्य उपस्थापन सरणी अत्यन्तं महत्वपूर्णा। अहं दुःखितो भवामि यत् सर्वं अवतरणिकायाम् एव व्यपगतं। यो हि अस्माकं विचार विषयः आसीत् मम्मटाचार्यस्य अविधा निरूपणं तत्समीपमपि अहं नागच्छम्। यदि कदाचित् अवसरः लभेय तदानीम् अवश्यमेव अहं कृतकृत्यः भवेम इति उक्त्वा अद्य अत्रैव अहं विरामं कामये। सर्वान् विदुषः सर्वान् विद्यार्थिनः सर्वान् जनांश्च स्वतः महत्वपूर्णान् मत्वा अभिवादये। ओम।